सङ्क्रुद्धद्विजराजकोऽप्यविरतं कुर्वन् द्विजैः सङ्गमम्। सङ्क्रुद्धद्विजराजकोऽप्यविरतं कुर्वन् द्विजैः सङ्गमम्। वाणीपद्धतिदूरगोऽपि सततं तत्साहचर्यं वहन्। वाणीपद्धतिदूरगोऽपि सततं तत्साहचर्यं वहन्। अश्रान्तं पशुदुर्लभोऽपि कलयन् पत्यौ पशूनां रतिम्। अश्रान्तं पशुदुर्लभोऽपि कलयन् पत्यौ पशूनां रतिम्। श्रीकामाक्षि तव स्मितामृतरसस्यन्दोमयि स्यन्दताम्। श्रीकामाक्षि तव स्मितामृतरसस्यन्दोमयि स्यन्दताम्। श्रीकामाक्षि महेश्वरे निरुपमा प्रेमाङ्कुरप्रक्रमम्। श्रीकामाक्षि महेश्वरे निरुपमा प्रेमाङ्कुरप्रक्रमम्। नित्यं यः प्रकटीकरोति सहजामुन्निद्रयन्माधुरीं। नित्यं यः प्रकटीकरोति सहजामुन्निद्रयन्माधुरीं। तत्तादृक्तव मन्दहासमहिमा मातः कथं मानितां। तत्तादृक्तव मन्दहासमहिमा मातः कथं मानितां। तन्मूर्ध्ना सुरनिम्नगां च कलिकामिन्दोश्च तां निन्दति। तन्मूर्ध्ना सुरनिम्नगां च कलिकामिन्दोश्च तां निन्दति। ये माधुर्यविहारमण्डपभुवो ये शैत्यमुद्राकराः। ये माधुर्यविहारमण्डपभुवो ये शैत्यमुद्राकराः। ये वै सद्यदशाविशेषसुभगास्ते मन्दहासाङ्कुराः। ये वै सद्य दशाविशेषसुभगास्ते मन्दहासाङ्कुराः। कामाक्ष्या सहजं गुणत्रयमिदं पर्यायतः कुर्वताम्। कामाक्ष्या सहजं गुणत्रयमिदं पर्यायतः कुर्वताम्। वाणीगुम्भनडम्बरे च हृदये कीर्तिप्ररोहे च मे। वाणीगुम्भनडम्बरे च हृदये कीर्तिप्ररोहे च मे। कामाक्ष्या मृदुलस्मितांसुनिकरा दक्षान्तके वीक्षणे। कामाक्ष्या मृदुलस्मितांसुनिकरा दक्षान्तके वीक्षणे। मन्दाक्षग्रहिला हिमद्युतिमयूखाक्षेपदीपाङ्कुराः। मन्दाक्षग्रहिला हिमद्युतिमयूखाक्षेपदीपाङ्कुराः। दाक्ष्यं पक्ष्मलयन्तु माक्षिकगुडद्राक्षाभवं वाक्षु मे। दाक्ष्यं पक्ष्मलयन्तु माक्षिकगुडद्राक्षाभवं वाक्षु मे। सूक्ष्मं मोक्षपथं निरीक्षितुमपि प्रक्षालयेयुर्मनः। सूक्ष्मं मोक्षपथं निरीक्षितुमपि प्रक्षालयेयुर्मनः। जात्या शीतलशीतलानि मधुराण्येतानि पूतानि ते। जात्या शीतलशीतलानि मधुराण्येतानि पूतानि ते। गाङ्गानीव पयांसि देवि पटलान्यल्पस्मितज्योतिषां। गाङ्गानीव पयांसि देवि पटलान्यल्पस्मितज्योतिषां। ये नः पङ्कपरम्परामलिनतामेकाम्रनाथप्रिये। ये नः पङ्कपरम्परा मलिनतामेकाम्रनाथप्रिये। प्रज्ञान्यात् सुतरां मदीयधिषणां प्रक्षालयन्तु क्षणात्। प्रज्ञान्यात् सुतरां मदीयधिषणां प्रक्षालयन्तु क्षणात्। अश्रान्तं परतन्त्रितः पशुपतिस्त्वन्मन्दहासाङ्कुरैः। अश्रान्तं परतन्त्रितः पशुपतिस्त्वन्मन्दहासाङ्कुरैः। श्रीकामाक्षि तदीयवर्ण समता सङ्गेन शङ्कामहे। श्रीकामाक्षि तदीयवर्ण समता सङ्गेन शङ्कामहे। इन्दुं नाकधुनीं च शेखरयते मालां च धत्ते नवैः। इन्दुं नाकधुनीं च शेखरयते मालां च धत्ते नवैः। वैकुण्ठैरवकुण्ठनं च कुरुते धूलिचयैर्भास्मनैः। वैकुण्ठैरवकुण्ठनं च कुरुते धूलिचयैर्भास्मनैः। श्रीकाञ्चीपुरदेवते मृदुवचः सौरभ्यमुद्रास्पदम्। श्रीकाञ्चीपुरदेवते मृदुवचः सौरभ्यमुद्रास्पदम्। प्रौढप्रेमलता नवीनकुसुमं कुसुमं मन्दस्मितं तावकम्। प्रौढप्रेमलता नवीनकुसुमं मन्दस्मितं तावकम्। मन्दं कन्दलति प्रियस्य वदनालोके समाभाषणे। मन्दं कन्दलति प्रियस्य वदनालोके समाभाषणे। श्लेष्णे कुट्मलति प्ररूढपुलके चाश्लेषणे फुल्लति। श्लेष्णे कुट्मलति प्ररूढपुलके चाश्लेषणे फुल्लति। किं त्रैस्रोतसमम्बिके परिणतं स्रोतश्चतुर्थं नवं। किं त्रैस्रोतसमम्बिके परिणतं स्रोतश्चतुर्थं नवं। पीयूषस्य समस्ततापहरणं किं वा द्वितीयं वपुः। पीयूषस्य समस्ततापहरणं किं वा द्वितीयं वपुः। किं स्विन्नैकटिकं गिरो मधुरिमाभ्यासाय नव्यं पयः। किं स्विन्नैकटिकं गिरो मधुरिमाभ्यासाय नव्यं पयः। श्रीकाञ्चीपुरनायकप्रियतमे मन्दस्मितं तावकम्। श्रीकाञ्चीपुरनायकप्रियतमे मन्दस्मितं तावकम्। भूषावक्त्रसरोरुहस्य सहजा वाचां सखी शाश्वती। भूषावक्त्रसरोरुहस्य सहजा वाचां सखी शाश्वती। नीवी विभ्रमसन्ततेः पशुपते सौधीदृशां पारणा। नीवी विभ्रमसन्ततेः पशुपतेः सौधीदृशां पारणा। जीवातुर्मदनश्रियः शशिरुचेरुच्चाटनी देवता। जीवातुर्मदनश्रियः शशिरुचेरुच्चाटनी देवता। श्रीकामाक्षि गिरामभूमिमयते हासप्रभामञ्जरी। श्रीकामाक्षि गिरामभूमिमयते हासप्रभामञ्जरी। सूतिस्वेतिमकन्दलस्य वसति शृङ्गारसारश्रियः। सूतिस्वेतिमकन्दलस्य वसति शृङ्गारसारश्रियः। पूर्तिः सूक्तिछरी रसस्य लहरी कारुण्यपाथोनिधेः। पूर्तिः सूक्तिछरी रसस्य लहरी कारुण्यपाथोनिधेः। वाटी काचन कौसुमी मधुरिमस्वाराज्यलक्ष्म्यास्तव। वाटी काचन कौसुमी मधुरिमस्वाराज्यलक्ष्म्यास्तव। श्रीकामाक्षि ममास्तु मङ्गलकरी हासप्रभा चातुरी। श्रीकामाक्षि ममास्तु मङ्गलकरी हासप्रभा चातुरी। जन्तूनां जनिदुःखमृत्युलहरी सन्तापनं कृन्ततः। जन्तूनां जनिदुःखमृत्युलहरी सन्तापनं कृन्ततः। प्रौढानुग्रहपूर्णशीतलरुचो नित्योदयं बिभ्रतः। प्रौढानुग्रहपूर्णशीतलरुचो नित्योदयं बिभ्रतः। श्रीकामाक्षि विसृत्वरा इव करा हासाङ्कुरास्ते हठात्। श्रीकामाक्षि विसृत्वरा इव करा हासाङ्कुरास्ते हठात्। आलोकेन निहन्युरन्धतमसस्तोमस्य मे सन्ततिम्। आलोकेन निहन्युरन्धतमसस्तोमस्य मे सन्ततिम्। उत्तुङ्गस्तनमण्डलस्य विलसल्लावण्यलीला नटीः। उत्तुङ्गस्तनमण्डलस्य विलसल्लावण्यलीला नटीः। अङ्गस्य स्फुटमूर्ध्वसीमनि मुहुः प्राकास्यमभ्येयुषी। अङ्गस्य स्फुटमूर्ध्वसीमनि मुहुः प्राकास्यमभ्येयुषी। श्रीकामाक्षि तव स्मितद्युति ततिर्बिम्बोष्ठकान्त्यङ्कुरैः। श्रीकामाक्षि तव स्मितद्युति ततिर्बिम्बोष्ठकान्त्यङ्कुरैः। चित्राविद्रुममुद्रितां वितनुते मौक्तिं वितानश्रियम्। चित्राविद्रुममुद्रितां वितनुते मौक्तिं वितानश्रियम्। स्वाभाव्यात् तव वक्त्रमेव ललितं सन्तोषसम्पादनम्। स्वाभाव्यात् तव वक्त्रमेव ललितं सन्तोषसम्पादनम्। शम्भोः किं पुनरञ्चितस्मितरुचः पाण्डित्यपात्रीकृतम्। शम्भोः किं पुनरञ्चितस्मितरुचः पाण्डित्यपात्रीकृतम्। अम्भोजं स्वत एव सर्वजगतां चक्षुः प्रियं भावुकम्। अम्भोजं स्वत एव सर्वजगतां चक्षुः प्रियं भावुकम्। कामाक्षि स्फुरिते शरद्विकसिते कीदृग्विधं भाजते। कामाक्षि स्फुरिते शरद्विकसिते कीदृग्विधं भाजते। पुंभिर्निर्मलमानसैर्विदधते मैत्रीरसं निर्मला। पुंभिर्निर्मलमानसैर्विदधते मैत्रीरसं निर्मला। कर्तुं कर्मलयं च निर्मलतमां कीर्तिं लभन्तेतरां। कर्तुं कर्मलयं च निर्मलतमां कीर्तिं लभन्तेतरां। सूक्तिं पक्ष्मलयन्ति निर्मलगुणां यत्तावकाः सेवकाः। सूक्तिं पक्ष्मलयन्ति निर्मलगुणां यत्तावकाः सेवकाः। तत्कामाक्षि तव स्मितस्य कलया नैर्मल्यसीमानिधेः। तत्कामाक्षि तव स्मितस्य कलया नैर्मल्यसीमानिधेः। आकर्षन्नयनानि नाकि सदसां शैत्येन संस्तम्भयन्। आकर्षन्नयनानि नाकि सदसां शैत्येन संस्तम्भयन्। इन्दुं किं च विमोहयन् पशुपतिं विस्वार्तिमुच्चाटयन्। इन्दुं किं च विमोहयन् पशुपतिं विस्वार्तिमुच्चाटयन्। हिंसन् संसृतिडम्बरं तव शिवे हासाह्वयो मान्त्रिकः। हिंसन् संसृतिडम्बरं तव शिवे हासाह्वयो मान्त्रिकः। श्रीकामाक्षि मदीयतापतमसो विद्वेषणे चेष्टताम्। श्रीकामाक्षि मदीयतापतमसो विद्वेषणे चेष्टताम्। क्षेपीयः क्षपयन्तु कल्मषभयान् यस्माकमल्पस्मिता। क्षेपीयः क्षपयन्तु कल्मषभयान् यस्माकमल्पस्मिता। ज्योतिर्मण्डलचङ्क्रमास्तव शिवे कामाक्षि रोचिष्णवः। ज्योतिर्मण्डलचङ्क्रमास्तव शिवे कामाक्षि रोचिष्णवः। पीडा कर्मठ कर्म घर्म समय व्यापारतापानल। पीडा कर्मठ कर्म घर्म समय व्यापारतापानल। श्रीपातानवहर्ष वर्षणसुधा स्रोतस्विनी सीकरा। श्रीपातानवहर्ष वर्षणसुधा स्रोतस्विनी सीकरा। श्रीकामाक्षि तव स्मितैन्दवमः पूरे परिस्फूर्जति। श्रीकामाक्षि तव स्मितैन्दवमः पूरे परिस्फूर्जति। प्रौढां वारिधि चातुरीं कलयते भक्तात्मनां प्रातिभं। प्रौढां वारिधि चातुरीं कलयते भक्तात्मनां प्रातिभं। दौर्गत्यप्रसरास्तमः पटलिका साधर्म्यमा बिभ्रते। दौर्गत्यप्रसरास्तमः पटलिका साधर्म्यमा बिभ्रते। किं किं कैरवसाहचर्य पदवीरीतिं न धत्ते पदं। किं किं कैरवसाहचर्य पदवीरीतिं न धत्ते पदम्। मन्दारादिषु मन्मथारि महिषि प्राकास्य रीतिं निजां। मन्दारादिषु मन्मथारि महिषि प्राकास्य रीतिं निजां। कादाचित् कतया विसंख्य बहुसो वैसद्यमुद्रागुणः। कादाचित् कतया विसंख्य बहुसो वैसद्यमुद्रागुणः। श्रीकामाक्षि तदीय सङ्गमकला मन्दीभवत्कौतुकः। श्रीकामाक्षि तदीय सङ्गमकला मन्दीभवत्कौतुकः। सातत्येन तव स्मिते वितनुते स्वैरासना वासनां। सातत्येन तव स्मिते वितनुते स्वैरासना वासनां। इन्धाने भववीतिहोत्र निवहे कर्मौघचण्डानिला। इन्धाने भववीतिहोत्र निवहे कर्मौघचण्डानिलप्रौढिम्ना बहुलीकृते निपतितं सन्तापचिन्ताकुलं। प्रौढिम्ना बहुलीकृते निपतितं सन्तापचिन्ताकुलं। मातर्मां परिषिञ्च किञ्चिदमलैः पीयूषवर्षैरिव। मातर्मां परिषिञ्च किञ्चिदमलैः पीयूषवर्षैरिव। श्रीकामाक्षि तव स्मितद्युतिकणैः शैशिर्यलीलाकरैः। श्रीकामाक्षि तव स्मितद्युतिकणैः शैशिर्यलीलाकरैः। भाषाया रसनाग्रखेलनजुष शृङ्गारमुद्रा सखी। भाषाया रसनाग्रखेलनजुष शृङ्गारमुद्रा सखी। लीला जातरते सुखेन नियमस्नानाय मेनात्मजे। लीला जातरते सुखेन नियमस्नानाय मेनात्मजे। श्रीकामाक्षि सुधामयी वसिशिरा स्रोतस्विनी तावकी। श्रीकामाक्षि सुधामयी वसिशिरा स्रोतस्विनी तावकी। गाढानन्दतरङ्गिता विजयते हासप्रभा चातुरी। गाढानन्दतरङ्गिता विजयते हासप्रभा चातुरी। सन्तापं विरलीकरोतु सकलं कामाक्षि मच्चेतना। सन्तापं विरलीकरोतु सकलं कामाक्षि मच्चेतना। मज्जन्ती मधुरस्मितामरधुनि कल्लोलजालेषु ते। मज्जन्ती मधुरस्मितामरधुनि कल्लोलजालेषु ते। नैरन्तर्यमुपेत्य मन्मथमरुल्लोलेषु येषु स्फुटम्। नैरन्तर्यमुपेत्य मन्मथमरुल्लोलेषु येषु स्फुटम्। प्रेमेन्दुः प्रतिबिम्बितो वितनुते कौतूहलं धूर्जटेः। प्रेमेन्दुः प्रतिबिम्बितो वितनुते कौतूहलं धूर्जटेः। चेतः क्षीरपयोधिमन्थनचलद्रागाख्यमन्दाचला। चेतः क्षीरपयोधिमन्थनचलद्रागाख्यमन्दाचला। क्षोभव्यापृतिसम्भवां जननि ते मन्दस्मितश्रीसुधां। क्षोभव्यापृतिसम्भवां जननि ते मन्दस्मितश्रीसुधां। स्वादं स्वादमुदीतकौतुकरसा नेत्रत्रयी शाङ्करी। स्वादं स्वादमुदीतकौतुकरसा नेत्रत्रयी शाङ्करी। श्रीकामाक्षि निरन्तरं परिणमत्यानन्दवीचीमयी। श्रीकामाक्षि निरन्तरं परिणमत्यानन्दवीचीमयी। आलोके तव पञ्चसायकरिपोरुद्धामकौतूहला। आलोके तव पञ्चसायकरिपोरुद्धामकौतूहला। प्रेङ्खन्मारुतघट्टन प्रचलितादानन्ददुग्धाम्बुधे। प्रेङ्खन्मारुतघट्टन प्रचलितादानन्ददुग्धाम्बुधे। काचिद्वीचिरुदंचति प्रतिनवा संवित्प्ररोहात्मिका। काचिद्वीचिरुदंचति प्रतिनवा संवित्प्ररोहात्मिका। तां कामाक्षि कवीश्वरास्मितमिति व्याकुर्वते सर्वदा। तां कामाक्षि कवीश्वरा स्मितमिति व्याकुर्वते सर्वदा। सूक्तिः शीलयते किमद्रितनये मन्दस्मितात्ते मुहुः। सूक्तिः शीलयते किमद्रितनये मन्दस्मितात्ते मुहुः। माधुर्यागम सम्प्रदायमथवा सूक्तेस्तु मन्दस्मितं। माधुर्यागम सम्प्रदायमथवा सूक्तेस्तु मन्दस्मितं। इत्थं कामपि गाहते मम मनः सन्देहमार्गभ्रमिम्। इत्थं कामपि गाहते मम मनः सन्देहमार्गभ्रमिम्। श्रीकामाक्षि न पारमार्थ्य सरणिस्फूर्तौ निधत्ते पदम्। श्रीकामाक्षि न पारमार्थ्य सरणि स्फूर्तौ निधत्ते पदम्। क्रीडालोलकृपासरोरुहमुखी सौधाङ्गणेभ्यः कवि। क्रीडालोलकृपासरोरुहमुखी सौधाङ्गणेभ्यः कवि। श्रेणी वाक्परिपाटि कामृतझरी सूतिगृहेभ्यः शिवे। श्रेणी वाक्परिपाटिकामृतझरी सूतिगृहेभ्यः शिवे। निर्वाणाङ्कुर सार्वभौमपदवी सिंहासनेभ्यस्तव। निर्वाणाङ्कुर सार्वभौमपदवी सिंहासनेभ्यस्तव। श्रीकामाक्षि मनोज्ञमन्दहसित ज्योतिः कणेभ्यो नमः। श्रीकामाक्षि मनोज्ञमन्दहसित ज्योतिः कणेभ्यो नमः। आर्यामेव विभावयन् मनसि यः पादारविन्दं पुरः। आर्यामेव विभावयन् मनसि यः पादारविन्दं पुरः। पश्यन्नारभते स्तुतिं स नियतं लब्ध्वा कटाक्षच्छविम्। पश्यन्नारभते स्तुतिं स नियतं लब्ध्वा कटाक्षच्छविम्। कामाक्ष्या मृदुलस्मितां सुलहरि ज्योत्स्नावयस्यान्वितां। कामाक्ष्या मृदुलस्मितां सुलहरि ज्योत्स्नावयस्यान्विताम्। आरोहत्यपवर्गसौधवलभिमानन्दवीचिमयीम्। आरोहत्यपवर्गसौधवलभिमानन्दवीचिमयीम्। इति श्रीकामाक्षी चरणारविन्दमिलिन्देन मूककविना विरचितायां नवरसालङ्कारव्यङ्ग्यसङ्गतायां मूकपञ्चशत्यां मन्दस्मितशतकम्। हरिः ओम्।